ॐ श्रीकृष्णपरमात्मने नमः हरि ॐ क्षेत्रे कुरुक्षेत्रक्षेत्रे कुरुक्षेत्र समावेतयुत्सवः समावेतमयुस्वयुत्सवः मामकाः पाण्डविश्चैव కిమకువత సంజయ సంజయరాశుడు పలికను దుర్దరాశుడు పలికను ఓ సంజయ ఓ సంజయ కురుక్షేత్రములోని కురుక్షేత్రములోని ధర్మక్షేత్రాల్లో ధర్మక్షేత్రాల్లో నా నా తనైలు తనైలు పాండు పాండు తనైలు తనైలు యుద్ధం యుద్ధం చేయబోరిన వారై श्रेयसूरिनवानैः समकूलिन एव चेत् कर्मणां कृष्ण पुनर्योगं च शंससि यच्छ्रेयये तयोरेकम् तन्मे ब्रूहि सुनिश्चितम् संन्यासः कर्मयोगश्च निःश्रेयसकरा उभौ तयोस्तु कर्म कर्मयोगो विशिष्टते संयासी यो न द्वेषी न काङ्क्षति निवो हि महाबाहो बन्धत् प्रमुच्यते साङ्ख्ययोगौ पृथग् बाला प्रवदन्ति न पण्डिताः एकमप्यासितै तैः सम्यक् तैः प्राप्यते स्थानम्

कुर्वन्नपि न लिप्यते नैव किञ्चित् करोमीति युक्तो मेत् तत्वित् प्रशन् शृण्वन् विघ्रन् गच्छन् स्वपन् स्वसन् प्रलपन् विसृजन् गृहन् निन् निन्निमिषन् निमिषन्नपि इन्द्रियाणि द्रियार्थेषु वर्तान्त इति धारयान् ब्रह्माणाध्याय कर्माणि सज्ञानं त्यक् करोति यः लिप्यते न కురుక్షేత్రుత్సవ సమామక పాండవై మమకీస్వాత సంజయ సంజయా ధృతరాష్ట్రు పలిగలు పలికెను ఓ సంజయ ఓ సంజయ కురుక్షేత్రములోని కురుక్షేత్రములోని ధర్మక్షేత్రాల్లో ధర్మక్షేత్రాల్లో నా తనైలు తనైలు పాండు పాండు తనైలు తనైలు యుద్ధం యుద్ధం చేయగోలిన వారై వారై సమకూడిన తరువాత ఏమి చే कन्मे ब्रूहि सुनिश्चितम् सन्न्यासः कर्मयोगश्च निःश्रेयसकरा उभौ तयोस्तु कर्म सन्न्यासात् कर्मयोगो विशिष्टते सम्बन्धत् प्रवृच्यते साङ्ख्ययोगौ पृथक् बाला प्रवदन्ति न पण्डिताः एकमप्याश्रितैः सम्यक् प्राप्यते स्थानं तद्योगैरपि गम्यते एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति संयासस्तु महाबाहो दुःखमाप्तु मयोगतः मा योगयुक्तो मुनिर्ब्रह्मा न चिरेणाधिगच्छति योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मा भूतात्मा, भूतात्मा कुर्वन्नपि न नैव किञ्चित् करोमीति युक्तो मै नृण्वन् सृशन् विघ्रन् गच्छन् स्वपन् स्वसन् प्रलपन् विसृजन् गृहन् निन, निन्निमिषन् निमिषन्नपि इन्द्रियार्थेषु वर्तान्तैति धारयान् ब्रह्माणाध्याय कर्माणि